જય શ્રી કૃષ્ણ મિત્રો ઉત્સવનું મહિમા ચેનલમાં આપનું સ્વાગત છે મિત્રો આજના વિડીયોમાં આપણે શ્રી સુક્તમ સ્તોત્રનો પાઠ સાંભળીશું શ્રી ગણેશાય નમ હરિઓમ વર્ણામ હરિણીમ સુવર્ણ રજસામ ચંદ્રાં હિરણમયી લક્ષ્મી જાત વેદો લક્ષ્મી મનપગામિની यस्या हिरण्यविन्देयं गामश्वं पुरुषानहम् अश्वपूर्वारथमध्या हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवये श्रीमार्देवी जुषतां कासोऽस्मिता हिरण्यप्राकारम् आर्द्वा ज्वलन्ती तृप्ता तर्पयन्तीं पद्मे स्थितां पद्मवर्णा तामीहोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणम् अहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तौ वृक्षोऽथ बिल्व तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मी। उपेतु मा देवसख कीर्तिश्च मणिनाशः प्रादुर्भूतो सुराष्ट्रेस्मिन् कीर्तिं बुद्धिं ददातु मे क्षुप्तिपासा मला ज्येष्ठा अलक्ष्मि नाशयाम्यहम् अभूतिं समृद्धिं च सर्वा गृहात् गन्धद्वारा दुराधर्षा नित्यपुष्टा करिषिणी ईश्वरी सर्वभूतानां तामीहोपह्वये श्रियं मनसः काममाकृतिं वाच सत्यमसी महे पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कदम श्रियं वासय मे कुले मातरं पद्ममालिनीं आपसृच्छन्तु स्निग्धानि चिकलितवस मे गृहे नीचदेवीं मातरं श्रियं वासय मे कुले आर्द्रा पुष्करिणीं पुष्टिं पिङ्गला पद्ममालिनीं चन्द्रां हिरण्मयी लक्ष्मी जातवेदो म आवह आर्द्वायकरिणीं यष्टिं हेममालिनीं मा सूर्यां हिरणमयी लक्ष्मी जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभुतं गावो दास्यो स्वान्विन्देयं पुरुषानहम् यः प्रयतो भूत्वा जुहुयादाज्यमन्वहं सूक्तं पञ्चदशर्च श्रीकाम सततं जपेत् पद्मानने पद्मऊरु पद्माक्षी पद्मसंभवे तन्मे भजसि पद्माक्षि येन सौख्यं लभाम्यहम् अश्वदाये गौदाये धनदाये महाधने धनं मे लभतां देवि सर्वकामाश्च देहि मे पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलायताक्षि विश्वप्रिये विष्णुमनोनुकुले त्वत्पादपद्मं मयि सन्निधत्स्व पुत्रपौत्रं धनं धान्यं हस्त्यस्वादिगवेरथं प्रजानां भवसि माता आयुष्मन्तं करोतु मे धनम् धनं वायु धनं सूर्यो धनं वसु धनम् इन्द्रो वरुणं धनमस्तु मे वेनतेय सोमं पिब सोमं पिबतु वृतः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः ना क्रोधो न च मात्सर्य न ना लोभो नाशुभामति भवन्तीकृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सरसिजनिलये सरोजहस्ते धवल्तरासुखगन्धमाल्यशोभे भगवति हरिवल्लभे मनोग्ने प्रसीद मह्यं विष्णुपत्नी देवी माधवी माधवप्रियां लक्ष्मीप्रियसखीं મહાલક્ષ્મી ચમ વિષ્ણુપત્ની ધીમી તોલક્ષ્મી પ્રચોદયાત શ્રીવર્ચસ્વમાં આયુષ્યમા આરોગ્યમાં વિદ્યાશોભમાન મહીયતે ધાન્ય ધન પશુ બહુપુત્રલાભ શતસંસર દીર્ધમાયુ એ શ્રીસૂકત સમાપ્ત બુલુ લક્ષ્મી માત કી જય